जय बोलो 24 तिरंकर भगवान की जय। बोलो आदि ब्रह्मा 1008 आदिनाथ भगवान की जय। बोलो विश्वंदनी 1008 महावीर भगवान की जय। बोलो देवादिदेव 1008 चिंतामणि पांचनाथ भगवान की जय। बोलो देवादिदेव 1008 चंदा प्रभु भगवान की जय। बोलो देवादिदेव 1008 शांतिनाथ भगवान की जय। ओम नमः सिद्धेभ्य, ओम नमः सिद्धेभ्य, ओम नमः सिद्धेभ्य। श्री वीतरागै नमः। ओम नमो हरते भगवते श्रीमते पांच तीर्थंकराय द्वादश गण प्रवेष्टिताय शुक्ल ध्यान पवित्राय सर्वज्ञाय स्वयंभुवे सिद्धाय बुद्धाय परमात्माने परम सुखाय त्रिलोकमयी व्याप्ते अनंत संसार चक्र परिमर्दनाय अनंत दर्शनाय अनंत ज्ञानाय अनंत वीर्याय अनंत सुखाय सिद्धाय बुद्धाय त्रिलोक वसंकराय सत्य ज्ञानाय सत्रामणे धरणेंद्र फणामंडल मंडिताय ऋषियारका श्रावक श्राविका प्रमुख चतुर्संग उपसर्ग विनाशनाय घातिक्रम विनाशनाय घातिक्रम विनाशनाय अपवादम छिंचिंदे विंदे मृत्युम अतिकामम रतिकामम क्रोधम अग्निम शत्रुम सर्वोपसर्गम सर्वविघ्नं सर्वभयं सर्वराजभयं सर्वचोरभयं सर्वदुष्टभयं सर्वमृगभयं सर्वात्मचक्रभयं सर्वपरमन्त्रं सर्वशूलरोगं सर्वक्षयरोगं सर्वकुष्ठरोगं सर्वक्रूररोगं सर्वनरमारे सर्वगजमारी सर्वमासमारी सर्वगोमारी सर्वमहिषमारी सर्वधान्यमारी सर्ववृक्षमारी सर्वगुलमारी सर्वपत्रमारी सर्वपुष्पमारी सर्वफलमारी सर्वराष्ट्रमारी सर्वदेशमारी सर्वविषमारी सर्वेतांसाग्नि व्यानिव्यम सर्ववेदनीयम सर्वमोहनीयम सर्वकर्माष्टकम। ओम सुदर्शन महाराज चक्र विक्रम सत्यजो बल सौरवीर शांते सर्वजनानंदनम सर्वभ्यानंदनम सर्वगोकुलानंदनम सर्वग्राम नगर खेड़ा कटवट मत्तन पत्तन दौड़मुख शंभानंदनम सर्वलोकानंदनम सर्वदेशानंदनम सर्वयजमानंदनम सर्वदुःखानंदे दे पच पच कुट कुट शीघ्रम शीघ्रम यः सुखं त्रिलोकेषु व्याधिवसन् वर्जितम् अव्ययं क्षेमारोग्यं स्वस्तिरस्तु विधीयते। शिवमस्तु। कुलगोत्रधन्नान्यं चंद्रप्रभास मल्ली वर्धमान पुरुषोत्तम शीतल मुनि सुब्रत नेमिनाथ पार्श्वनाथ तेभ्यो नमः। अस्माकं श्री मुकुल जैन सपरिवार एवं समस्त दिगंबर जैन समाजस्य एवं समस्त उपस्थित जन देखने वाले सुनने वाले करने वाले सर्व शांति भवतु स्वाहा। ओम ह्रीं रमास्य नमः सर्वपुत्र शांति गुरु गुरु स्वाहा। ओम ह्रीं रमास्य नमः सर्वपुत्र शांति गुरु गुरु स्वाहा। ओम ह्रीं रमास्य नमः सर्वपुत्र शांति गुरु गुरु स्वाहा। ओम ह्रीं रमास्य नमः सर्वपुत्र शांति गुरु गुरु स्वाहा। ओम ह्रीं रमास्य नमः सर्वपुत्र शांति गुरु गुरु स्वाहा। ओम ह्रीं रमास्य नमः सर्वपुत्र शांति गुरु गुरु स्वाहा। ओम ह्रीं रमास्य नमः सर्वपुत्र शांति गुरु गुरु स्वाहा। ओम ह्रीं रमास्य नमः सर्वपुत्र शांति गुरु गुरु स्वाहा। ओम ह्रीं रमास्य नमः सर्वपुत्र शांति गुरु गुरु स्वाहा। सम्पूजिकानां प्रतिपालकानां यते निशामान्वितपोदिनानां देशस्थिराष्ट्रस्य पुरस्य राज्ञं करोति शान्तिं भगवान् जिनेन्द्रं करोति शान्तिं भगवान् जिनेन्द्रं करोति शान्तिं भगवान् जिनेन्द्रम्।